केन्द्रीय मंत्रिमंडलेन दूरसंचार क्षेत्रे चतुर्दशभ्यः संरचनात्मकेभ्यः प्रक्रिया संबद्धेभ्यः परिष्कारेभ्यः स्वीकृतिः दत्ता। एतेन निर्णयेन उपभोक्तॄणां हितरक्षा भविष्यति, अपि च वृत्त्यवसराः उत्पन्नाः भविष्यन्ति। प्रधानमन्त्रिणा उक्तं यत् एतत् दूरसंचारक्षेत्राय ऐतिहासिकं क्षणम् अस्ति। ऑटो ड्रोन क्षेत्राभ्यां केन्द्रीयेण मंत्रिमंडलेन महत्वपूर्णः निर्णयः कृतः। ऑटो कॉम्पोनेंट ड्रोन उद्योगेभ्यः PLI योजना आरब्धा अस्ति। एषा योजना 26,850 कोटि रूप्यकात्मिका भविष्यति। अनेन पदक्षेपेण सम्बद्धक्षेत्रेषु अतिरिक्तानां प्रायः 7.5 लाख वृत्तीनाम् अवसराः अपि उपलब्धाः भविष्यन्ति। प्रधानमंत्री नरेंद्र मोदी अद्य दिल्ल्यां रक्षाकार्यालय परिसराणाम् उद्घाटनं करिष्यति। नूतनेषु रक्षाकार्यालय परिसरेषु सेना, नौसेना, वायुसेनानां, रक्षामन्त्रालयस्य, सशस्त्रबलानां च प्रायः 7,000 संख्याकानाम् अधिकारिणाम् उपवेशनार्थं व्यवस्था भविष्यति। उपराष्ट्रपतिः, प्रधानमंत्री, लोकसभायाः अध्यक्षः च संयुक्तरूपेण देशस्य नूतनायाः संसद टीवी वाहिन्याः शुभारम्भं कृतवन्तः। सर्वे आशां प्रकटितवन्तः यत् एषा वाहिनी लोकतन्त्रं दृढं करिष्यति। संयुक्त राष्ट्र मानवाधिकार परिषदः मञ्चस्य दुरुपयोगं कृत्वा भारतम् अभिलक्ष्य मिथ्या दुर्भावनापूर्ण प्रचारार्थं भारतेन पाकिस्तानं तर्जितम्। भारतेन उक्तं यत् पाकिस्तानम् अल्पसंख्याकानाम् अधिकाराणां रक्षायां विफलम् अस्ति, अतः तत् भारताय उपदेशं न कुर्यात्। अपि च संयुक्त राष्ट्र महासचिवेन उक्तं यत् अस्माकं समीपे तालिबान शासनेन सह मध्यस्थायै सीमिता क्षमता अस्ति। तेनोक्तं यत् संयुक्त राष्ट्रस्य अल्पः प्रभावः अस्ति। अभिवादये, अहमस्मि ऋचा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। ऑटो ड्रोन क्षेत्रयोः भारतं विश्वस्तरीयं कर्तुं केन्द्रीयेण मन्त्रिमण्डलेन महत्वपूर्णः निर्णयः कृतः। ऑटो कॉम्पोनेंट ड्रोन उद्योगेभ्यः PLI योजना आरब्धा अस्ति। एषा योजना 26,850 कोटि रूप्यकात्मिका भविष्यति। अनेन पदक्षेपेण सम्बद्धक्षेत्रेषु अतिरिक्तानां प्रायः 7.5 लाख वृत्तीनाम् अवसराः अपि उपलब्धाः भविष्यन्ति। केन्द्रीय मंत्रिमंडलेन दूरसंचार क्षेत्रे चतुर्दशभ्यः संरचनात्मकेभ्यः प्रक्रिया संबद्धेभ्यः परिष्कारेभ्यः स्वीकृतिः दत्ता। एतेन निर्णयेन उपभोक्तॄणां हितरक्षा भविष्यति, अपि च वृत्त्यवसराः उत्पन्नाः भविष्यन्ति। प्रधानमन्त्रिणा उक्तं यत् एतत् दूरसंचार क्षेत्राय ऐतिहासिकं क्षणम् अस्ति। प्रधानमंत्री नरेंद्र मोदी अद्य राजधान्यां दिल्ल्यां कस्तूरबा गांधी मार्गस्थानाम् अफ्रीका एवेन्यू स्थितानां च रक्षाकार्यालय परिसराणाम् उद्घाटनं करिष्यति। प्रधानमंत्री रक्षाकार्यालय परिसरं गमिष्यति। सेना, नौसेना, वायुसेनानाम् अधिकारिभिः च सह संवादं करिष्यति। नूतनेषु रक्षाकार्यालय परिसरेषु सेना, नौसेना, वायुसेनानां, रक्षामन्त्रालयस्य, सशस्त्रबलानां च प्रायः 7,000 संख्याकानाम् अधिकारिणाम् उपवेशनार्थं व्यवस्था भविष्यति। एतानि भवनानि आधुनिकानि, सुरक्षितानि, कार्यसम्पादनदृष्ट्या सुविधाजनकानि भविष्यन्ति, अपि च अत्र स्वल्पः ऊर्जाव्ययः भविष्यति। भवनसञ्चालनस्य प्रबन्धनाय नियन्त्रणकेन्द्रम् अपि स्थापितमस्ति। एतानि भवनानि पर्यावरणानुकूलानि अपि सन्ति। राष्ट्रपतिः रामनाथ कोविन्दः सितंबर मासे 16तः 19 दिनाङ्कपर्यन्तं हिमाचलप्रदेशस्य यात्रायां भविष्यति। राष्ट्रपतिः सितंबर मासे 17 दिनाङ्के पृथक् राज्यरूपेण हिमाचलप्रदेशस्य संघटनस्य स्वर्ण जयन्त्याः अवसरे
हिमाचलप्रदेश विधानसभायाः विशेषसत्रं सम्बोधयिष्यति। ततः राष्ट्रपतिः 18 दिनाङ्के शिमलायां राष्ट्रियलेखापरीक्षा लेखाकादम्याः 18अधिक-2000 19-2000 च भारतीयलेखापरीक्षायाः लेखासेवायाः च प्रशिक्षूणाम् अधिकारिणां प्रशिक्षणसत्रस्य समापनसमारोहे सहभागं करिष्यति। उपराष्ट्रपतिः वेंकैया नायडुः, प्रधानमन्त्री नरेन्द्र मोदी, लोकसभायाः अध्यक्षः ओम बिरला च देशस्य नूतनायाः संसद टीवी वाहिन्याः शुभारम्भं कृतवन्तः। ह्यः अन्ताराष्ट्रिय लोकतन्त्र दिवसस्य अवसरे अस्याः वाहिन्याः शुभारम्भः अभवत्। सर्वे आशां प्रकटितवन्तः यत् एषा वाहिनी लोकतन्त्रं दृढं करिष्यति। अत्रावसरे उपराष्ट्रपतिः राज्यसभायाः सभापतिः च एम वेंकैया नायडुः अवदत् यत् एतां संसद टीवी वाहिनीं प्रति सर्वेषाम् अपेक्षा अस्ति यत् एषा पुष्टेः अनन्तरम् एव सूचनां प्रदास्यति। Information with confirmation is more than ammunition. I am sure that the parliamentary television will provide information with confirmation. प्रधानमन्त्री नरेन्द्र मोदी अत्र अवसरे उक्तवान् यत् भारतं लोकतन्त्रस्य जननी अस्ति। तेन उक्तं यत् भारताय लोकतन्त्रं न केवलम् एका व्यवस्था अपितु एकः विचारः अस्ति। 21वीं शताब्द्यां सञ्चारसंवादाभ्यां क्रान्तिः भवति। श्रीमोदी उक्तवान् यत् विषयवस्तु यदि सम्यक् भवति तर्हि जनानां स्वतः एव आसक्तिः भवति। 21वीं सदी तो विशेष रूप से संचार और संवाद के जरिए रिवॉल्यूशन ला रही है। ऐसे में ये स्वाभाविक हो जाता है कि हमारी संसद से जुड़े चैनल भी इन आधुनिक व्यवस्थाओं के हिसाब से खुद को ट्रांसफॉर्म करें। संसद टीवी की टीम ने इस दिशा में कई प्रोग्राम प्लान भी किए हैं। ये प्रोग्राम्स अमृत महोत्सव की भावना को जन जन तक पहुंचाने में काफी मदद करेंगे। लोकसभाध्यक्षः ओम बिरला स्वतन्त्रतायाः अमृत महोत्सवस्य अवसरे संसद टीवी वाहिन्याः शुभारम्भम् अभिलक्ष्य प्रसन्नता प्रकटिता। स्वतंत्रता प्राप्ति के 75 वर्ष पूर्ण होने जा रहे हैं, जिसके उपलक्ष्य में देश भर में हम आजादी का अमृत महोत्सव मना रहे हैं। राष्ट्रीय गौरव के ऐसे क्षण में आज संसद टीवी का शुभारंभ बेहद खुशी का मौका है। राष्ट्रपतिना रामनाथ कोविंदेन 51 परिचारिकाभ्यः राष्ट्रिय फ्लोरेंस नाइटिंगेल पुरस्काराः प्रदत्ताः। राष्ट्रपतिः कोविड महामारी काले परिचारिकाणाम् अमूल्य योगदानं प्रशंसितवान्। तेनोक्तं यत् सूच्यौषधीकरणाभियानस्य सफलतायाम् एतासां परिचारिकाणां महत्वपूर्णं योगदानमस्ति। कोविड-19 महामारी के दौरान हमारी नर्सों ने कर्तव्यपरायणता की इसी भावना का परिचय दिया। नर्सों द्वारा प्रदत्त अमूल्य योगदान के परिणाम स्वरूप ही हमें महामारी से लड़ने में सहायता मिल सकी। हमारी नर्सों ने अपने सतत प्रयासों से देश की आबादी के एक बड़े हिस्से का टीकाकरण कर पाने की उल्लेखनीय उपलब्धि हासिल करने में मदद की है। भारत में एक दिन में 1 करोड़ से अधिक लोगों के टीकाकरण की विशिष्ट उपलब्धि हमारी नर्सों की कर्तव्य निष्ठा और अथक प्रयासों से ही संभव हो पाई है। बृहदुद्योग मन्त्रालयस्य सचिवः अरुणः गोयलः उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः चिन्तनमस्ति यत् भारतं स्वचालितक्षेत्रे शीर्षं स्थानं प्राप्नुयात्। तेनोक्तं यत् अद्यतनीयः मन्त्रिमण्डलीयः निर्णयः अस्यां दिशि महत्वपूर्णः पदक्षेपः भविष्यति। माननीय प्रधानमंत्री जी की विजन है कि कैसे भारत विश्व में सबसे ऊपर आए, कैसे आत्मनिर्भर भारत बने।
उसमें टेक्नोलॉजी का सबसे बड़ा रोल है। तो जिस तरफ आने वाले समय में ऑटो इंडस्ट्री विश्व भर में जाएगी, अगर वो देखें तो हमें देखना पड़ेगा कि कौन सी सप्लाई चेन्स भारत में नहीं है या कमज़ोर है। ये सोच है प्रधानमंत्री जी के भारत को मैन्युफैक्चरिंग हब बनाया जाए फ्यूचर टेक्नोलॉजीज़ का, उसको प्राप्ति की तरफ ये PLI स्कीम बनी है। संयुक्त राष्ट्र मानवाधिकार परिषदः मंचस्य दुरुपयोगं कृत्वा भारतम् अभिलक्ष्य मिथ्या दुर्भावनापूर्ण प्रचारार्थं भारतेन पाकिस्तानं तर्जितम्। भारतेनोक्तं यत् पाकिस्तानम् अल्पसंख्याकानाम् अधिकाराणां रक्षायां विफलम् अस्ति, अतः तत् भारताय उपदेशं न कुर्यात्। संयुक्त राष्ट्र महासचिवेन उक्तं यत् अस्माकं समीपे तालिबान शासनेन सह मध्यस्थायै सीमिता क्षमता अस्ति। तेनोक्तं यत् संयुक्त राष्ट्रस्य अल्पः प्रभावः अस्ति। जम्मूकश्मीरस्य विकासाय केन्द्रप्रशासनेन प्रयासरताः सन्ति। जम्मूकश्मीरे केन्द्रीय मन्त्रिभिः यात्रायाः कारणात् राज्यस्य विकासं तीव्रीभूताः। अस्मिन् क्रमे ह्यः द्वाभ्यां मन्त्रिभ्यां राज्यस्य यात्रा अनन्तरं विकासपरियोजनानाम् आरम्भः कृतः। केन्द्रप्रशासनस्य जनसम्पर्ककार्यक्रमस्य अन्तर्गतं केन्द्रीय सूक्ष्म लघु मध्यमोद्योगमन्त्रिणा नारायण राणे इत्यनेन साम्बा जनपदस्य विजयपुरस्य यात्रा कृता। तत्र तेन अनेकेषां विकासकार्याणाम् उद्घाटनम् आभासीय माध्यमेन कृतम्। तत्रैव केन्द्रीय संचार राज्यमन्त्रिणा देवुसिंह चौहानेन पुलवामायाः यात्राः कृत्वा अनेकासां विकास परियोजनानाम् आरम्भः कृतः। भारतेन कोरोना संक्रमणस्य विरुद्ध संघर्षे नूतनं कीर्तिमानं स्थापितम्। केन्द्रीय स्वास्थ्य परिवार कल्याण मंत्रालयानुसारि राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं देशे अधुना यावत् 49,00,000+ कोटितः अपि अधिकानि कोरोना प्रतिरोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि सन्ति। ह्यः सायं 7 वादनं यावत् 57 लक्षाणि सूच्यौषधानि वितरितानि। उत्तर प्रदेश प्रशासनं 5 विशेषज्ञानां 10 चिकित्सकानां च एकं दलं फिरोजाबादं प्रेषयति, यत्र गतमासे डेंगू संक्रमण कारणात् 60 जनाः मृत्युम् उपगताः। मुख्यमन्त्रिणा योगिना आदित्यनाथेन एतत् दलं निर्दिष्टं यत् शीघ्रं फिरोजाबादं गत्वा रोगिणां चिकित्सार्थं तत्र 1 सप्ताहपर्यन्तं तिष्ठेयुः। केन्द्रस्य राज्यानां च पक्षतः विशेषज्ञानां चिकित्सकानां च अनेकानि दलानि पूर्वतः एव फिरोजाबादे सन्ति। जनपदस्य मुख्यः स्वास्थ्याधिकारी उक्तवान् यत् राज्यस्य भिन्न चिकित्सालयेषु 458 रोगिणः उपचाराधीनाः सन्ति, येषु 163 च रोगिणः डेंगू रोगेण ग्रस्ताः सन्ति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।